केयूराणि न भूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजा वागेका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणं वाग्भूषणं भूषणं वाग्भूषणं भूषणं नमस्सहृदयेभ्यः संस्कृतानुरागिभ्यः। श्रावणपूर्णिमा नाम अतीव पवित्रतमा तिथिः। यस्यां तिथौ वेदाध्येतारः छात्राः स्वाधीतवेदविद्यायाः वीर्यवत्तासिद्धये उपाकर्मनामकं कर्म आचरन्ति। एवं सर्वे द्विजाः नूतनं यज्ञोपवीतं धृत्वा विशेषेण गायत्रीजपं कुर्वन्ति। तस्मिन् दिवसे इतोपि विशेषः एकः वर्तते। सः विशेषः सकलभारतीयैः आदरणीयः विषयः संस्कृतदिवसोत्सवनामकः विषयः। संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः इति आर्योक्तिः वर्तते। संस्कृतभाषा नाम देवभाषा। प्राचीनकाले महर्षिप्रभृति इदानीन्तनकाले साधारणमानवपर्यन्तं सर्वैः अभ्यस्यमाना वर्तते संस्कृतभाषा। संस्कृतभाषया संस्कृतिः सम्यक् अवगम्यते। कुत इति चेत् संस्कृतिः संस्कृताश्रिता इति आर्योक्तिः वर्तते। संस्कृतिः सम्यक् ज्ञायते कदा यदा तु संस्कृतभाषायाम् अस्माकं परिश्रमः सिद्ध्यति तदा संस्कृतिः सम्यक् ज्ञायते। संस्कृतेः ज्ञानार्थम् आधुनिककाले बहवः जनाः प्रयतमानाः सन्ति। किन्तु संस्कृतभाषायाम् अध्ययनं कुर्याम इति विषयं विस्मृत्य संस्कृतिं साक्षात् अवगन्तुम् अनूदितान् ग्रन्थान् पठित्वा तत्रैव प्रयत्नं कुर्वन्ति। एतादृशप्रयत्नः सम्यक् संस्कृतेः ज्ञानार्थं न सिद्ध्यति, किन्तु आत्मतृप्त्यै तत्र अनूदितग्रन्थेषु परिश्रमः सहकरोति। पूर्वकालप्रभृति गुरुकुलपद्धतिः एका प्रचलति।
तस्मिन् गुरुकुले छात्राः गुरुम् आश्रित्य आदौ संस्कृतज्ञानम् अवाप्य अनन्तरं शास्त्रेषु वेदेषु च परिश्रमं कुर्वन्तः सन्ति। इदानीं गुरुकुलपद्धतिः तत्र तत्र दृश्यते, न तु सर्वत्र। गुरुकुलेष्वपि संस्कृतभाषायाः अध्ययने प्राधान्यं नास्ति, किन्तु वेदमात्रस्य अध्ययने प्राधान्यम् अधिकतया वर्तते। एवं बहवः जनाः भगवद्गीतां पठितुम् इच्छन्ति, सौन्दर्यलहरी यादि स्तोत्रग्रन्थान् पठितुमिच्छन्ति। केवलं पठनेनैव आत्मतृप्तिं लभन्ते बहवः जनाः। वेदस्य पठनेन वा, स्तोत्राणां पठनेन वा, भगवद्गीतादि ग्रन्थानां पठनेन वा पठनमात्रेणैव आत्मतृप्तिं लभन्ते। किन्तु समाजस्य संस्कारवृद्धिः कथं भवति एवं चेत् यत् पठ्यते तदवश्यं ज्ञायमानं भवेदेव। भगवद्गीता पठ्यते, पठनानन्तरं किं कर्तव्यमित्युक्ते तस्य ज्ञानार्थं पृथक् प्रयत्नः अवश्यं करणीयः भवति। अत एव महाकविना उक्तम् अधीतिबोध आचरणप्रचारणैः इति। आदौ यस्य कस्यापि विषयस्य अध्ययनं भवेत्। अध्ययनं नाम पठनरूपाध्ययनं। कंठस्थीकरणार्थं प्रयत्नः आवश्यकः। वेदः कंठस्थीकरणीयः, शास्त्रग्रन्थान् कंठस्थीकुर्युः। एवं वाङ्मये विद्यमानो विषयः प्रथमतः कंठस्थीकरणार्थम् एव विनियुज्यते। अनन्तरं यत् कंठस्थीकृतं तस्य ज्ञानार्थं संस्कृतशिक्षणं प्राप्तव्यमस्ति। येन केनापि छात्रेण वेदम् अधीयानेन वा छात्रेण वा भगवद्गीतादि ग्रन्थानां पठनं कुर्वाणेन वा छात्रेण वा येन केनापि संस्कृतज्ञानार्थं पृथक् परिश्रमः करणीय एव। किन्तु संस्कृतपरिश्रमविषये मन्दादराः वर्तन्ते वेदच्छात्राः वा त इतरस्तोत्रपठितारः वा। एवं चेत् संस्कृतिः कथं ज्ञायते? भगवद्गीतायाः पठनमात्रेण भगवद्गीतायां कः विषयः वर्तते इति अवगन्तुं शक्यते वा? बीजं न भवति तर्हि वृक्षः उत्पाद्यते वा? एवमेव संस्कृतेः ज्ञानार्थं संस्कृतभाषायाः ज्ञानम् आवश्यकम्। इदानीं केचन वदन्तः सन्ति संस्कृतभाषायाः अध्ययने आवश्यकता नास्ति, अनूदितग्रन्थाः वर्तन्ते खलु भगवद्गीतायाः एवं सौन्दर्यलहर्यादि स्तोत्रग्रन्थानां वा अनूदितग्रन्थाः भवन्ति। तान् अनुवादान् अस्मदनुकूलभाषया विज्ञाय वयं संस्कृतिं जानीमः। संस्कृतिविषये यं कमपि विषयं वक्तुं प्रभवामः इति केचन वदन्ति। तथापि संस्कृतस्य ज्ञानं समग्रतया सिद्ध्यति इति वक्तुं न शक्यते। अस्माकं
शास्त्रं तावत् प्रथमतः कथयति प्रमाणसिद्धिः स्यादिति। अस्माकं दर्शनेषु प्रतिपादितः प्रथमो विषयः कः इत्युक्ते प्रमाणम् एव प्रथमो विषयः। प्रामाण्यज्ञानं सम्पादयितुं शास्त्राणाम् अध्ययनम् अवश्यं कर्तव्यं। शास्त्राणाम् अध्ययनं नाम स्वानुकूलया भाषया नैव, संस्कृतमाध्यमेनैव महर्षिभिः शास्त्रग्रन्थान् उपनिबबन्धुः। तन्माध्यमेनैव संस्कृतमाध्यमेनैव शास्त्रग्रन्थानां पठनम् अस्माभिरपि कर्तव्यम्। एवं कृत्वा संस्कृतिं सम्यक् अवगन्तुं वयं समर्थाः भवामः। केचन विदेशीयसंस्कृतिम् आश्रित्य आङ्ग्लभाषायां तदितरविदेशीयभाषायां वा परिश्रमं कृत्वा यत्किञ्चित् अनूदितग्रन्थानाम् आङ्ग्लभाषायाम् अनूदिताः ये ग्रन्थाः वर्तन्ते तान् पठित्वा वयं धर्मं वक्तुं समर्थाः, तत्त्वं वक्तुं ब्रह्मतत्त्वं वक्तुं समर्थाः इति केचन स्वसामर्थ्यं प्रकटयन्ति। ते धूर्ताः एव भवन्ति। ये च संस्कृतभाषायां परिश्रमं न कुर्वन्ति तेषां वाङ्मयविषये वक्तुम् अधिकारः नास्त्येव। केचन वदन्ति पाण्डित्यं पण्डितानां कृते एव भवति, पाण्डित्यं विनापि वयं सम्यक् सर्वान् विषयान् ज्ञातुं समर्थाः एव खलु इति। पाण्डित्यं नाम पृथक्, ज्ञानं नाम पृथक् नैव। पाण्डित्यं ज्ञानम् उभयमपि समानमेव। पाण्डित्यं नाम ज्ञानमेव भवति। शास्त्रस्य ज्ञानं प्रामाण्यपूर्वकं, प्रामाण्यबुद्धिपूर्वकम् अस्माकं प्रामाण्यज्ञानं वर्तते। तर्हि वयं यत्किमपि सत्यं तत्त्वं वक्तुं वयं समर्थाः भवेम। प्रामाण्यज्ञानं नास्ति तर्हि अस्माकं सामर्थ्यं कथं भवति? अतः अस्माकं वाङ्मये सर्वत्र परिदृश्यमानो विषयः प्रमाणम् इति विषयः एव प्रथमतः परिदृश्यते। प्रमाणं कतिविधं भवति इत्युक्ते प्रत्यक्षप्रमाणम्, अनुमानप्रमाणम्, आगमप्रमाणम् इति प्रमाणत्रयं केचन स्वीकुर्वन्ति। केचन अर्थापत्तिः अनुपलब्धिः इति इतरप्रमाणानि अपि स्वीकुर्वन्ति। किन्तु तत्र प्रधानतया अस्माकं वाङ्मयम् अवगन्तुं प्रत्यक्ष अनुमान आगमप्रमाणानाम् आवश्यकता अतीव वर्तते। प्रमाणं कतिविधम् इति न जानन्ति, किन्तु अस्माकं वाङ्मये तत्त्वं वक्तुं सामर्थ्यम् आत्मनि स्थापयन्ति, आपादयन्ति। सामर्थ्यापादनेन आत्मनि समर्थः इति वक्तुं न शक्यते खलु। अत एव भाषायां परिश्रमः सर्वेणापि करणीय एव। यस्तु संस्कृतिं ज्ञातुम् इच्छति, संस्कृतिविषयम् अधिकृत्य विशेषान् उपदेष्टुम् इच्छति, उपनिषदः अर्थम् उपदेष्टुम् इच्छति यः कश्चिदपि, सः अवश्यं संस्कृतभाषायां परिश्रमं कुर्यात्। प्रथमतः अस्माकं देशे एकः दोषः वर्तते।
सहृदयाः अन्यथा मा चिन्तयन्तु। वेदाध्येतॄणां गृहे संस्कृतसम्भाषणस्य स्थितिर्नास्ति। अत एव संस्कृतसम्भाषणं विदेशीयानां गृहेषु तत्र परिवर्तितम् अभूत्। भारतदेशे ये च वेदाध्ययनं कुर्वन्तः सन्ति ते तावत् सम्भाषणार्थं संस्कृतभाषायां परिश्रमं कृत्वा अनन्तरं शास्त्राध्ययनार्थं विशेषपरिश्रममपि कुर्वन्ति तर्हि इयं भाषा किमर्थं विदेशं गच्छति? अस्माकं देशे सम्भाषणार्थं संस्कृतभाषा न भवति। विदेशेषु विदेशीयाः एतद्देशे वर्तमानाः प्रवासभारतीयाः तत्र संस्कृतसम्भाषणार्थं परिश्रमं कृत्वा परस्परं संस्कृतसम्भाषणं कर्तुम् इच्छन्तः सन्ति। ईदृशी स्थितिः वेदाध्येतॄणां गृहेषु कथं न भवति? अत एव वेदाध्येतारः प्रथमं संस्कृतभाषायां परिश्रमं कृत्वा वेदपाठशालासु संस्कृतसम्भाषणं कर्तुं सामर्थ्यं सम्पाद्य संस्कृतभाषायां परिश्रमं कुर्वाणाः संस्कृतसम्भाषणं कर्तुं सामर्थ्यं प्राप्य अनन्तरं वेदस्य अध्ययने प्रवृत्ताः भवन्ति तर्हि वेदः अर्थपूर्वकम् अधीयते। एवमेव केचन संस्कृतज्ञाः वर्तन्ते, तेषां वेदस्वरूपं न ज्ञातं। केचन वेदपण्डिताः वर्तन्ते, तेषां संस्कृतभाषायां परिश्रमाभावात् संस्कृतसम्भाषणं कर्तुम् असामर्थ्यम्। एवं रीत्या भारतदेशे तावत् लोपद्वयम् अस्माकं भारतीयेषु परिदृश्यते। अतः सर्वे सम्भाषणार्थं संस्कृतभाषायां परिश्रमं कुर्युः। विशिष्य वेदाध्येतारः ये वर्तन्ते छात्राः, ते सम्भाषणार्थं परिश्रमं कृत्वा अनन्तरं वेदाध्ययने प्रवृत्तिं गच्छन्तु। पूर्वकालतः अपि अस्मिन् काले विदेशीयेषु आदरभावः लुप्तः अस्ति अस्माकं भारतीयसंस्कृतौ। एतत् सम्यक् ज्ञायते एव। किमर्थम् ईदृशी स्थितिः कुतः आगता इत्युक्ते अस्माकं भारतदेशे संस्कृतसम्भाषणं कर्तुं समर्थाः विरलाः वर्तन्ते, बहवः न सन्ति। अतः संस्कृतभाषादिवसोत्सवं पुरस्कृत्य अस्माकं प्रार्थना एका वर्तते। ये च संस्कृतभाषायां परिश्रमं कुर्वाणाः सन्ति, कृतवन्तश्च, तदस्माकं प्रार्थना एका अस्ति। भारतीयानां कृते अस्माकं प्रार्थना, सर्वे तावत् संस्कृतसम्भाषणार्थं संस्कृतभाषायां परिश्रमं कुर्वन्तु। शनैः शनैः काव्येषु शिक्षणार्थमपि संस्कृतभाषा उपयुज्यते। काव्यानि मनसः आकर्षणार्थम् अतीव उपयुज्यन्ते। चित्तशुद्ध्यै काव्यानां पठनं कर्तव्यं, सर्वैरपि कर्तव्यं। संस्कृतकाव्येषु चमत्कारः बहिः वक्तुं न शक्यते। कीदृशः आनन्दः जायते भारतीयकाव्यानां पठनेन इति
प्रश्ने अस्माकं तम् आनन्दं वर्णयितुं शक्तिर्नास्ति। उत्तमः आनन्दः, ब्रह्मानन्दसदृशः आनन्दः काव्यपठनात् सिद्ध्यति। तस्मादानन्दात् चित्तशुद्धिः प्राप्यते। तत्र तत्त्वं चिन्तयितुम्, आत्मतत्त्वं ब्रह्मतत्त्वं चिन्तयितुम् अस्माकं चित्तस्य शक्तिः आयाति काव्यानां पठनेन। पात्रशुद्धेः अनन्तरं क्षीरप्रक्षेपः भवति तर्हि तत्पात्रं क्षीरं रक्षति। पात्रशुद्धिः न भवति तर्हि तत्पात्रं क्षीरं नाशयति। एवमेव चित्तं नाम एकं पात्रं। काव्यैः कलाभिश्च एतत् चित्तं शुद्धं भवति तर्हि तत्रस्थविषयः यः वर्तते, तत्त्वरूपो विषयः, ब्रह्मरूपो विषयः यः वर्तते, सः शुद्धः तत्र भासते, शुद्धः तत्र स्थिरीभवति। अत एव चित्तशुद्ध्यर्थं संस्कृतभाषणं कुर्यात् मानवः। अस्माकं भारतदेशस्य सौभाग्यमेतत् यत् संस्कृतसम्भाषणं कर्तुम् अस्माकं योग्यता वर्तते भारतीयानाम्। अत एव भारतीयता संस्कृतसम्भाषणेन, संस्कृतज्ञानेनैव सिद्ध्यति। भारतदेशे जन्म यः प्राप्नोति सः भारतीयः, तस्य भारतीयता वर्तते इति वक्तुं न शक्यते। यस्तु भारतदेशे जन्म प्राप्य संस्कृतं शिक्षितुम् उद्युक्तो भवति, संस्कृतसम्भाषणार्थं वा संस्कृतग्रन्थानां पठने वा सामर्थ्यं सम्पादयति, सः भारतीयः भवति। तस्य भारतीयता सत्यसिद्धा वर्तते। इमं विषयम् अज्ञात्वा वयं सर्वे भारतीयाः इति संस्कृतभाषायां परिश्रमम् अकुर्वाणाः ये वर्तन्ते ते कृपया मा वदन्तु। भारतीयाः नैव ते। भारतदेशे जन्म प्राप्नोति यः कश्चिदपि भवतु, सः संस्कृतसम्भाषणं कर्तुं समर्थः स्यात्। स्त्री वा पुरुषो वा बालो वा वृद्धो वा यः कश्चित् संस्कृतसम्भाषणार्थं शिक्षणं प्राप्नुयात्। गतेऽपि वयसि ग्राह्या विद्या सर्वात्मना बुधैः इति अस्माकं नीतिः वर्तते। वयः गतं खलु, पुनः संस्कृतसम्भाषणार्थं किमर्थं शिक्षणं प्राप्नुयामहम् इति कश्चन वदति। नैव, तथा वक्तुम् अवकाशो नास्ति। गतेऽपि वयसि ग्राह्या विद्या, वयः गतं चेदपि सः संस्कृतसम्भाषणे समर्थ एव। तदर्थं संस्कृतभाषायां शिक्षणं प्राप्नुयादेव। एवं विचार्य सर्वे भारतीयाः तत्र संस्कृतसम्भाषणार्थं मतिं प्राप्य तत्र परिश्रमं कर्तुं विशेषप्रयत्नम् अनुसरन्तु। भारतदेशे वर्तमानाः ये भारतीयाः ते, विदेशेषु वर्तमानाः ये भारतीयाः, प्रवासभारतीयाः ते अपि च इमान् विषयान् सम्यक् मनसि निधाय संस्कृतभाषावृद्ध्यै सर्वे प्रयतमानाः भवन्तु इति अहम् आशासे। सर्वेत्र सुखिनः सन्तु, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। अस्मिन् देशे सर्वे सुखिनः सन्तु।
सुखं कथं भवन्ति, सुखेन कथं भवन्ति? सुखं नाम क्षणिकं सुखं सुखं नैव। यत् सुखं चित्तं शोधयति तदेव सुखम् उत्तमं सुखं भवति। यत् सुखं चित्तं रञ्जयति तत् सुखं क्षणिकमेव सुखं भवति। चित्तशोधनार्थं चित्तशुद्ध्यै सुखं कुत्र भवति इत्युक्ते येन शास्त्राणाम् अध्ययनार्थं प्रयत्नः क्रियते, येन संस्कृतभाषणे शिक्षणं प्राप्तुं प्रयत्नः क्रियते, यस्तु संस्कृतस्य सम्भाषणं कुर्वन् आनन्दम् अनुभवति तस्य सुखमेव चित्तशोधकं सुखं भवति। विद्यायां परिश्रमं कुर्वाणः एकं सुखं प्राप्नोति। एवं शास्त्राणां ज्ञानेन एकं सुखं प्राप्नोति। भारतीयशास्त्रेषु परिश्रमं कुर्वन् कश्चन अत्र एतद्वाक्यस्य ज्ञानानन्तरं मम तु अधिकः आनन्दः अस्ति इति स्वम् आनन्दं प्रकटयति। तादृशः आनन्दः चित्तं शोधयति। सत्कर्म कुर्वाणः अनेन कर्मणा अहं महान्तम् आनन्दम् अनुभवामि इति कथयति। तत्कर्म तस्य चित्तं शोधयति। ज्ञानपूर्वकं कर्म, ज्ञानपूर्वकं वाक्यं, ज्ञानपूर्वकं चिन्तनं यद्वर्तते तत्सर्वमपि अस्माकम् उत्तमं सुखं सम्पादयति। तेन सुखेन चित्तशुद्धिः अवश्यं भवत्येव। अस्माकं शास्त्रेषु प्रथमविषयः एकः वर्तते, चित्तं शोधयेत् इति। चित्तस्य शुद्धिः आवश्यकी। तदनन्तरं विषयस्य तत्त्वविषयस्य स्थिरता भवति, चित्ते स्थिरता भवति। एवं रीत्या विचार्य सर्वेत्र सुखिनः सन्तु। यत् सुखं चित्तशोधकं वर्तते तत् सुखं सम्पाद्य सर्वे सुखिनः भवन्तु। तेन सुखेन सर्वे निरामयाः भवन्तु। क्षणिकसुखेन आमयः सिद्ध्यति। आमयो नाम रोगः। अस्माकं शरीरे रोगः कथमायाति इत्युक्ते परम्परया अस्माकं कामाः भवन्ति। तैः कामैः चित्तं मलिनं भवति। यत् काम्यते तत् सम्पाद्यते, किन्तु सम्पादितं तद्वस्तु क्षणिकमेव सुखं ददाति। तेन सुखेन चित्तं मलिनं भवति। अतः यत् सुखम् अस्माकम् आरोग्यसिद्धिं करोति तत् सुखं वयम् अपेक्षामहे। अतः सर्वे निरामयाः सन्तु, सर्वे भद्राणि पश्यन्तु। लोके तावत् अमङ्गलकराणि वस्तूनि द्रष्टुम् इच्छन्ति, अमङ्गलकरान् विषयान् श्रोतुम् इच्छन्ति बहवः। भद्रं कर्णेभिः शृणुयाम देवाः। वेदः वदति भद्रं शृणोतु, भद्रं पश्यतु इति। अतः भद्रं श्रोतुं, भद्रं द्रष्टुम् अस्माकं सर्वदा बुद्धिः स्यात्। अतः सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। तादृशः पुरुषः कदाचिदपि दुःखं न प्राप्नोति इति उपदेशस्य अर्थः। इमम् उपदेशं मनसि निधाय संस्कृतभाषायां विशिष्टां
शिक्षां प्राप्य विशिष्टं परिश्रमं कृत्वा सर्वे संस्कृतज्ञाः भवन्तु इति संस्कृतदिवसोत्सवसन्दर्भे अस्माकं प्रार्थना वर्तते। इमां प्रार्थनां मनसि निधाय सर्वे सफलाः भवन्तु संस्कृतभाषणेन इति आशासानः भवदीयः श्रीनिवासशर्मा। श्रेयो भूयात् सकलजनानाम्।